ॐ नमो भगवते वासुदेवाय। पञ्चमस्कन्दः अथ पञ्चमोऽध्यायः। ऋषभ उवाच नायं देहो देहभाजां नृलोके कष्टान् कामान् अर्हते विड्भुजां ये तपो दिव्यं पुत्रगायेन सत्वं शुद्ध्येद्यस्मात् ब्रह्म सौख्यं त्वनन्दं महत्सेवां द्वारमाहुर्विमुक्तेः तमोद्वारं योषिदां सङ्गिसङ्गं महान्तस्ते समचित्ता प्रशान्ता विमन्यवः सुहृदः साधवो ये वा महिषे कृतसौहृदार्था जनेषु देहम्बरवार्तिकेषु गृहेषु जायात्मजारितमत्सु न प्रीतियुक्ता यावदर्थाश्च लोके नूनं प्रमत्तः कुरु देवि कर्म यदिन्द्रियप्रीतय आपृणोति न साधु मन्ये यद आत्मनोय अन्नस्सन्नभिक्लेशद आसदेहः पराभवस्तावदबोधजातो यावन्न जिज्ञासद आत्मतत्त्वं यावत् क्रियास्तावदिदं मनो वै कर्मात्मकं येन शरीरबन्धकम् एवं मनः कर्म वशं प्रयुङ्क्ते अविद्यायात्मन्युपधीयमाने प्रीतिर्न यावन्मयि वासुदेवे न मुच्यते देहयोगेन तावद् यदा न पश्यत्ययथा गुणेहां स्वार्थे प्रमत्त सहसा विपश्चित् गतस्मृतिर्विदन्ति तत्र तापा आसाद्यं मैथुन्यमगारमञ्जस पुंसः स्त्रिया मिथुनीभावमेतं तयोर्मिद्धो हृदय ग्रन्थिमाहुः अधो गृहक्षेत्रसुताप्तवित्तैर्ज्ञस्य मोहो यमहं ममेदि यदा मनो हृदय ग्रन्थिरस्य कर्मानुबन्धो दृढ आश्लषेधेद तदा जनसपरिवर्तते स्मात् मुक्तः परं यात्यधिकाय हेतुं हंसे गुरौ मयि भक्त्यानुवर्त्यां वृतृष्णया द्वन्द्वदिदीक्षया च सर्वत्र जन्तोर्व्यसनावगत्या जिज्ञासया तपसेका निवृत्त्याम् मत्कर्मभिर्मत्कथया च नित्यं मद्देव सङ्गात् गुणकीर्तिनाम्ने निर्वैरसाम्योपशमेन पुत्रा जिहासया देहगेहात्मबुद्धेः अध्यात्मयोगेन विविक्तसेवया प्राणेन्द्रियात्माभिजयेन सच्छ्रद्धया ब्रह्मचर्येण शश्वत् असम्भ्रमादेन यमेन वाचां सर्वत्र मत्मा भविचेक्षणेन ज्ञानेन विज्ञानविराजितेन योगेन धृत्युद्यमसत्त्वयुक्तो लिङ्गं व्यपोहेत् कुशलोऽहमाख्यं कर्माशयं हृदय ग्रन्थिबन्धम् अविद्यया साधितमप्रमत्तः अनेन योगेन यथोपदेशं सम्यग्व्यपोहो परमेतयोगात् पुत्राश्च शिक्ष्यांश्च नृपो गुरुर्वां मल्लोककामो मदनुग्रहार्थः इत्थं विमन्युरनुष्यदात्त जज्ञान् न योजयेल्कर्मसु कर्ममूढान् कं योजयन्मनुजोऽर्थं लभेद निपातयन्नष्टदृशं हि गर्ते लोकस्वयं श्रेषसि नष्टदृष्टिः रोर्थान् समीकेत निकाममामः अन्योन्यवैरः सुकलेशकेतो अनन्ददुःखं च न वेदमूढः कस्तं स्वयं तदभिज्ञो विपश्चित् अविद्यायामन्दरे वर्तमानं दृष्ट्वा पुनस्तं सकृणः कुबुद्धिं प्रयोजयेस्तुत्पदगं यथाग्धं गुरुर्न स स्यात् त्वजनो न सत्यात् पिता न स स्यात् जननी न सा स्यात् दैवं न तत्स्यानपदिश्च स स्यात् न मोजयेद्यत् समुपेत मृत्युम् इदं शरीरं मम दुर्विभाव्यं सत्वं हि मे हृदयं यत्र धर्मः पृष्ठे कृतो मे यदधर्म आरात् अधो हि मां वृषभं प्राहुरार्याः तस्मात्मवन्दो हृदयेन जाताः सर्वे महीयां सममुं सनाभम् अक्लिष्टबुद्ध्या भरदं भजध्वं शुश्रूषणं तद्भरणं प्रजानां
भूतेषु वीरुभ्ययुददुत्तमाये सर्युस्य पातेषु सबोधनिष्ठाकां ततो मनुष्या प्रमथास्तदोऽपि गन्धर्वसिद्धा विबुद्धानुगाये देवासुरेभ्यो मखवत्प्रधानां दक्षादयो ब्रह्मसुतास्तु तेषां भवः परःसोदविरिञ्जवीर्यकां समत्परोकं द्विजदेवदेवकां न ब्राह्मणैस्तु लये भूतमन्यत् पश्यामि विप्रा किमदः परं तु यस्मिन् नृभिप्रकृतं श्रद्धयाः अश्नामि कामं न तदाग्निहोत्रे धृधा तनूनुषदि मे पुराणि येनेकसत्त्वं परमं पवित्रं शमोदमः सत्यमनुग्रहश्च तपस्तितिक्षानुभवश्च यत्र मत्तोऽप्यनन्दात् परतः परस्मात् स्वर्गापवर्गाधिपतेर्न किञ्चित् येषां किमु स्यादितरेण तेषा मकिञ्जनानामयि भक्तिभाजां सर्वाणि मद्धिष्ण्यतया भवद्भिः चराणि भूतानि सुधा ध्रुवाणि सम्भावितक्ष्म्यानि पदे पदे वो विविक्तदृग्भिस्तदुहार्हणं मे मनोवचोद्यः करणे हि तस्य साक्षात्कृतं मे परिबर्हणं हि विना पुमान्येन महाविमोहात् कृतान्तपाशान विमुक्तोऽधुमीशेत् श्रीशुक उवाच एवं मनुषास्यात्मजन् स्वयं मनुशिष्टानभि लोकानुशासनार्थं महानुभावः परम सुहृद्भवगवान् ऋषभापतेश उपशमशीलानामुपरर कर्माणां महामुनीनां भक्तिज्ञानवैराग्यलक्षणं पारमहंस्य धर्ममुपशिक्षमाणः स्वतनयशदज्येष्ठं परमभागवतं भगवज्जनपारायणं भरणं धरणिपालानायाभिषिच्य स्वयं भवन एवोर्वरिदशरीरमात्रपरिग्रह उन्मत्त इव गगनपरिधानक प्रकीर्णशेष आत्मन्यारोपिताक मनीयो ब्रह्मावर्तात् प्रवव्राज जडान्तमूकबधिरपिशाचोन्मादगवदवधूत वेषोऽभिभाष्यमाणोऽपि जनानां गृहीतमौनव्रतस्तूष्णीं बभूव तत्र तत्र पुरग्रामकरखेडवाडकवर्वड शिबिरव्रजकोश सार्थगिरिवनाश्रमान्विष्यदनुपदमवनिचरापरसदै परिभूयमानो मक्षिकाभिरिव वनगज स्तर्जनदाडनावमेकष्टीवनग्राव शकृदृज प्रक्षेपपूदिवाददुरुक्तैस्तदवगणय नेवास संस्थान एतस्मिन् देहोपलक्षणे सदपदेश उभयानुभवस्वरूपेण स्वमहिमावस्थानेन समारोपिताहम माभिमानत्वाब्द विखण्डितमानाः पृथिवीमेकचरः परिबभ्राम अधिसुकुमारकरचरणोर स्थल विपुलबाह्वं सगलवदनाद्यवयव विन्यास प्रकृतिसुन्दर स्वभावहास सुमुखो नवनलिनदलायमान शिशिरतारारुणायतनयन रुचिरः सदृश सुभग कपोल कर्णकण्डनासो विगूढस्मितवदन महोत्सवेन पुरवनितानां मनसि कुसुमशरासनमुपदधानः पराङ्गवलम्बमान कुटिलजडिलत पिशकेश भूरिभारो वधूतमलिन निज शरीरेण गृहगृहीत इवादृश्यत यर्हि वाव स भगवान् लोकमिमं योगस्याधा प्रतिपमिवाचक्षाणस्तत् प्रतिक्रियाकर्म भीमत्सिदमिद व्रजमागजरगमास्थितः शयान एवाश्नादि पिबति खादत्यवह्मेहति ह्रदति स्मचेष्टमान उच्चरित आदिग्लोदेशः तस्य हय पुरीश सुरभिगद सौगन्ध वायुस्तं देशं दशयोजनं
समन्दात् सुरभिं चकार एवं गोमृगकार चर्यया व्रजस्तिष्ठस्नासीन शयानक कागमृगगोचरित पिबति खादत्यममहेति स्म इति नानायोगचर्याचरणो भगवान् कैवल्यपतिः ऋषभो विरदवरमहानन्दानुभव आत्मनि सर्वेषां भूतानात्मभूते भगवति वासुदेव आत्मनो व्यवधानानन्दरोदरभावेन सिद्धः समर्थार्थ परिपूर्णो योगैश्वर्याणि वैहाय समनोज वान्धर्धान परकाय प्रवेशदूरग्रहणादीनि यदृच्छयोपगतानि नाञ्जसा नृप हृदयेनाभ्यनन्दत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे ऋषभदेवानुचरिते पञ्चमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्द नारायण अखिल गुरो भगवन् नमस्ते।